नाट्यारम्भश्लोकं प्रणम्य शिरसा देवो पितामह महेश्वरः नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणाय दुदाहृतं देवतानां शिरस्तस्तु गुरुनामस्य संस्थितः वक्षस्तक्षैव विप्राणं शेषे त्वनियमोद्भवेत् विष्णुशक्तिसमुत्पन्ने चित्रवर्णे महेतले अनेकरत्नसम्पन्ने भूमिदेवी नमोऽस्तु ते। समुद्रवसने देवी पर्वतस्तनमण्डले नाट्यं करिष्य भूदेवी पादगूतं क्षमस्व वे। कटिकर्णा समायात्रा कूर्परांसा शिरस्तथा समुन्नतमुरक्षैव सौष्ठवं नाम तद्भवेत्। प्रायेण करणे कार्सो वामो वक्षस्थितकरः चरणश्चानुगच्छापि दक्षिणस्तु भवेत् करः।